ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्यै बीजरूपे नमोस्तुते। तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः। परम सम्मान्यः अतीव विद्वांसः अस्मिन् आमुखपटले सन्नद्धाः अस्माकं सुहृदः अन्ये शास्त्रजिज्ञासवः बान्धवाः अस्माकं भ्रातरः भगिन्यश्च अथ च अत्र सन्नद्धाः कार्यक्रमस्य संयोजकाः शिक्षाशास्त्र विभागस्याध्यक्षाः प्रोफेसर झांवरियाः सर्वान् विदुषः मनसा प्रणम्य स्वकीयं व्याख्यानं कर्तुम् उत्सहे। मान्याः पाठे अस्माभिः शब्दब्रह्मणः कीदृशं स्वरूपम् अथ च अस्मिन् जगति शब्दब्रह्मणः प्रतिमा का शब्दब्रह्मणः प्राप्तेः साधनं किम् उपायः कः मार्गं किम् पंथाः कः इति विषये चर्चिता अस्माभिः अवगता अवबोधिता च। पूर्वं गतदिवसे पाठे समागतः अयं सिद्धान्तः यत् सः शब्दब्रह्मणः वेदरूपेण प्रतिष्ठितः वर्तते। सः शब्दस्वरूपः ईश्वरः तत् शब्दब्रह्म वेदरूपेण प्रतिष्ठितं वर्तते। अथ च प्राप्तेः साधनमपि वेदराशिः एव वर्तते इति अस्माभिः अवगतम्। मान्याः तस्मिन्नेव क्रमे अग्रेपि परिचर्चा वर्तते। अस्माभिः पूर्वमेव गतदिवसे एतद् विषये ज्ञापितं यत् प्रारम्भतः अर्थात् अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्ततेऽर्थभावेन प्रक्रिया जगतो यतः इति प्रथमश्लोकात् चतुर्थश्लोकपर्यन्तं शब्दब्रह्मणः स्वरूपकथनं वर्तते। कीदृशः ईश्वरः कीदृशं तत् शब्दब्रह्म वर्तते इत्यस्मिन् विषये प्रथमश्लोकात् चतुर्थश्लोकपर्यन्तं परिचर्चा वर्तते। तदनन्तरं पंचमश्लोकात्
दशम श्लोक पर्यंतम षट्सु श्लोकेषु शब्द ब्रह्मणः प्रतिमा का शब्द ब्रह्मणः प्राप्तेः साधनं किम् इत्यस्मिन् विषये परिचर्चा वर्तते। मान्याः गतदिवसे शब्द ब्रह्मणः प्राप्तेः साधनम् अस्माभिः अधीतं चर्चितम्। इदानीमपि नवम श्लोकात् अग्रे नवम दशम अनयोः श्लोकयोः तत्र शब्द ब्रह्मणः प्राप्तेः साधनम् अथवा शब्द ब्रह्मणः किं का प्रतिमा वर्तते इत्यस्मिन् विषये परिचर्चा वर्तते। पश्यामः। श्लोकः वर्तते सत्या विशुद्धिः तत्रोक्ता विद्यैवैकपदागमा युक्ता प्रणवरूपेण सर्ववादा विरोधिनी। अयं श्लोकः तत्र नवमः श्लोकः वर्तते। अत्र श्लोके पश्यामः सत्या विशुद्धिः तत्र वेदे उक्ता एतत् सर्वं विद्या इत्यस्य विशेषणं वर्तते। सत्या विद्या विशुद्धिः यत्र काचित् दोषः नास्ति, काचित् दुष्टता नास्ति, कश्चन दोषः नास्ति, एतादृशी विशुद्धिः युक्ता सा विशुद्धि युक्ता सा विद्या वर्तते। तो तत्र विद्या इत्यस्यैव इदमपि विशेषणं सत्या विशुद्धिः तत्र वेदे उक्ता। सत्या विशुद्धिस्तत्रोक्ता विद्या एक पदागमा एकं पदं प्रणवरूपम् आगमः बोधकं यस्याः सा एक पदागमा। अर्थात प्रणवः एव बोधकत्वेन यत्र वर्तते, प्रणवः एव प्रवाचकः वर्तते, बोधकश्च वर्तते। तो तत्र एक पदागमा एतदपि विद्या इत्यत्र विशेषणम्। तो एक पदागमा विद्या, सत्या विद्या, विशुद्धिः विद्या, एतादृशी विद्या तत्र वेदे उक्ता। अपरंच प्रणवरूपेण युक्ता सर्ववादा अविरोधिनी सा विद्या। एतत्तु अस्य अन्वयः वर्तते। तत्र पदार्थं चिन्तयामः तदा कथयति सत्या। अस्माभिः उक्तमेव गत श्लोके अयं पक्षः अयं सिद्धान्तः समागतः आसीत् यत् तत्र द्वैतवादस्यापि प्रतिपादनं वर्तते, अद्वैतवादस्यापि प्रतिपादनं वर्तते। कुत्र? वेदे। नेह नानास्ति किंचन एकमेवाद्वितीयं ब्रह्म तत्त्वमसि इत्यादीनि वाक्यानि अद्वैत सिद्धान्तस्य पोषकानि वर्तन्ते। तथैव अन्यानि वाक्यानि श्रुतिवाक्यानि द्वासुपर्णा सयुजा सखायु इत्यादीनि वाक्यानि श्रुतिमूलकवाक्यानि द्वैतवादस्य प्रतिपादिकानि, द्वैतवादस्य पोषकानि वर्तन्ते। मान्याः यदि द्वयोः वादयोः एकत्रैव मूलं वर्तते चेत्
नूनम अयम तत्र इयं विचिकित्सा स्वाभाविकी यत् कः सिद्धान्तः कश्च अपसिद्धान्तः। तो तदेव अत्र उच्यते यत् प्रणवरूपा या विद्या वर्तते सा विद्या सर्ववाद अविरोधिनी वर्तते, कश्चनपि तत्र विरोधं न प्रदर्शयति। यत् प्रणवरूपा या विद्या वर्तते तस्यां विद्यायां कश्चन दोषः वर्तते। अर्थात प्रणवरूपा यतः संपूर्णस्य जगतः प्रकाशमानत्वं वर्तते, अग्रे एतत् वदिष्यन्ति। तो सत्या अर्थात सत्यत्वेन सा एव वर्तते। सत्या विशुद्धिः विशिष्टा शुद्धिः इति विशुद्धिः। कश्चनपि लेशमात्रमपि तत्र दोषस्य आशंका नास्ति, लेशमात्रमपि तत्र दोषः नास्ति। तो विशुद्धिः तत्र वेदे सत्या विशुद्धिः तत्र वेदे उक्ता कथिता। पुनः विद्या इत्यस्य तु एतत्तु विशेष्य पदं वर्तते। तो विशेष्य पदम् एक पदागम, तो एकं पदं प्रणव रूपम आगमः बोधकम यस्याः सा। अर्थात प्रणव रूपेण या विद्या बोधिता वर्तते, बोधकम प्रणवः वर्तते, यत्र बोधकत्वेन प्रणवः वर्तते सा विद्या। तो एतादृशी विद्या एक पदागमा विद्यैवैक पदागमा। पुनः प्रणव रूपेण युक्ता, सा प्रणव रूपेण अर्थात ओम इति रूपेण युक्ता वर्तते। अथ च अत्र सर्ववादा विरोधिनी, सर्वे वादाः इति सर्ववादाः, सर्ववादानां न विरोधिनी इति अविरोधिनी, न विरोधिनी इति अविरोधिनी, सर्ववादानां अविरोधिनी इति सर्ववादा विरोधिनी। अर्थात सर्ववादेषु इयं प्रणवरूपा विद्या अंगीकृता वर्तते। सर्ववादेषु सर्ववादविधिभिः आचार्यैः सर्ववाद द्वैत तत्र द्वैतवादिभिः अद्वैतवादिभिश्च अंगीकृता इयं प्रणवरूपा विद्या वर्तते। एतत् तात्पर्यं वर्तते। एक बार अगर हम हिंदी में चर्चा करें तो तात्पर्य ये है कि अभी उस शब्द ब्रह्म के स्वरूप, उस शब्द ब्रह्म की प्रतिमा और उसके प्राप्ति के उपाय का क्रम चल रहा है। उस क्रम में इन्होंने कहा कि यह वेद में कही हुई वह कौन सी विद्या है जो विद्या संपूर्ण घटात्मक पटात्मक जगत की सृष्टिकर्ता विद्या है, और वह विद्या सभी वादों में, द्वैतवाद में अथवा अद्वैतवाद में, सभी वादों में अंगीकृत विद्या है। ऐसी कौन सी विद्या है, ऐसा कौन सा तत्व है जो तत्व सभी को अंगीकार करना होता है। तो उसके लिए उन्होंने कहा कि एक प्रणव रूप जो विद्या है, वह प्रणव रूप विद्या सभी वादों में अंगीकार की गई है, और उसकी और कौन सी विशेषता वैशिष्ट्य है, तो उसके लिए उन्होंने कहा सत्या, वही सत्य है, वही एक विद्या सत्य है। नान्यः पंथा विद्यते अयनाय, तद अतिरिक्त कोई उस ब्रह्म तक पहुंचाने वाला कोई साधन नहीं है। तो इसलिए उसने कहा कि भाई ब्रह्म तक पहुंचाने का यदि कोई साधन है तो मात्र
एक साधन है। वह कौन सा साधन है? प्रणव रूप विद्या। तो सत्या, वही सत्य है। विशुद्धि ही, विशिष्टा शुद्धि, विशुद्धि अर्थात अत्यंत शुद्ध है। उसमें शुद्धता का एक और प्रमाण आगे प्राप्त हो जाएगा जब ये कहेंगे सर्ववाद अविरोधिनी है। क्योंकि जो सिद्धांत होता है उस सिद्धांत को सभी को अंगीकार करना होता है। तो इसलिए विशुद्धि, इसलिए विशिष्टा शुद्धि, विशुद्धि उसमें है क्योंकि वो सभी वादों में अंगीकार की गई है। तो चलिए, विशुद्धि तत्र माने वेदे उक्ता, कथिता, कही गई है। और विद्या, ऐसी विद्या, विद्या माने बोधिका, ज्ञापिका, तो ऐसी विद्या। और एक पदागमा, वह अनेक पदों में नहीं है, उसके अनेक रूप नहीं है, विभिन्न रूप नहीं है, एक ही रूप है। एकम एव पदम पदम प्रणव रूपम बोधकम यस्याह, ऐसा कहा गया। तो एक ही पद, प्रणव रूप पद जो है जिसमें बोधकत्वेन उपस्थित है, माने केवल ओमकार रूप में, प्रणव रूप में विद्यमान है। और स्पष्ट करते उन्होंने लिखा कि वह एक पद कौन है? तो प्रणव रूप से युक्ता एक पदा वह विद्या है। और उस विद्या में कोई किसी भी वाद का विरोध नहीं है, या द्वैतवाद हो अथवा अद्वैतवाद हो। अद्वैतवाद के पोषक भी इस तत्व को अंगीकार करते हैं और द्वैतवाद के पोषक आचार्य भी इस तत्व को अंगीकार करते हैं। अनेन प्रकारेण तत्र प्रणव रूपा या विद्या वर्तते, सा विद्या सर्ववाद अविरोधिनी विद्या वर्तते। अथ च एषा विद्या प्रणव युक्ता विद्या वर्तते। तो एतत् सर्वम् अस्मिन् श्लोके समाख्यातम्। अस्तु, अग्रे अनेन प्रकारेण तत्र तात्पर्य रूपेण इदं समागतं यत् प्रणव रूपाया विद्या वर्तते। प्रणव रूपाया विद्या प्रणव रूपम यत् स्वरूपम वर्तते तदेव स्वरूपम तस्य ब्रह्मणः प्राप्तेः साधनं वर्तते। तत्र केषाञ्चिदपि आचार्याणां विरोधोऽपि नास्ति। सर्वे तत्र ऐकमत्यं कृत्वा सर्वे तत्र ऐकमत्येन तस्य प्रणवरूपस्य अंगीकरणं कुर्वन्ति, तस्याः प्रणवरूपविद्यायाः अंगीकरणं कुर्वन्ति। एतत् तात्पर्यम् अस्य श्लोकस्य वर्तते। अग्रे पुनः तस्य शब्द ब्रह्मणः प्राप्तेः साधनत्वेन एतत् अन्यतमं श्लोकम् आचार्यैः तत्र भर्तृहरिभिः अभाणि। किम्? अग्रे कथयति विधातुस्तस्य लोकानां अंगोपांग निबंधनाः विद्याभेदाः प्रतायन्ते ज्ञान संस्कार हेतवः। तदा कथयति अत्र एका जिज्ञासा जायते, यदि सा विद्या प्रणवरूपा या विद्या वर्तते, सा विद्या यदि एका एव वर्तते, विशुद्धा तत्र विशुद्धिः तत्र विद्यायां विशुद्धिः वर्तते चेत् विभिन्न रूपेण यत् प्रतिपादनं वर्तते तत् किमर्थं वर्तते?
एतत्तु भ्रमम उत्पादयति। भ्रमोत्पादकम भ्रमोत्पादकः अयं वादः वर्तते। द्वैतवादः अद्वैतवादः उभयोः वादयोः यत् श्रुतिमूलकत्वं वर्तते तत्तु भ्रमम् उत्पादयति। यतो हि कश्चन जिज्ञासुः चिन्तयति किं भोः अत्र द्वैतवादः समीचीनः अथवा अद्वैतवादः समीचीनः। द्वैतवादः ब्रह्म प्राप्तेः साधनं वर्तते अथवा अद्वैतवादः ब्रह्म प्राप्तेः साधनं वर्तते इति स्वाभाविकी जिज्ञासा। अथ च उभयोः यदि श्रुतिमूलकत्वं वर्तते चेत् इयम् आशंकापि भवति किं भोः अनयोर्मध्ये कः श्रेयः, अनयोर्मध्ये श्रेयान् कः। अनेन प्रकारेण तत्र एका विचिकित्सा भवति, आशंका भवति, जिज्ञासा च भवति। तस्याः जिज्ञासायाः विचिकित्सायाः निवारणाय तत्र पुनः अग्रे एतत् श्लोकम् आचार्येण उक्तम्। तत् श्लोकः अयं श्लोकः एतत् पद्यम् अयं श्लोकः आचार्येण उक्तः। विधातुस्तस्य लोकानां अंगोपांग निबंधनाः विद्याभेदाः ज्ञान संस्कार हेतवः प्रतायन्ते। अत्र विद्याभेदाः प्रतायन्ते एतत् विशेष्य पदं वर्तते। विद्याभेदाः प्रतायन्ते, विद्यायाः भेदः, विद्यायाः भेदाः इति विद्याभेदाः। तो विद्यायाः ये भेदाः वर्तन्ते ते भेदाः विद्याभेदाः इति पदेन अत्र बोधिताः वर्तन्ते। तो विद्याभेदाः प्रतायन्ते। कारणं किं वर्तते? ज्ञान संस्कार हेतवः, ज्ञान संस्कार हेतवः विद्याभेदाः प्रतायन्ते। अपरं किं वर्तते? तत्र अंगोपांग निबंधनाः, अंगोपांग निबंधनाः विद्याभेदा ज्ञान संस्कार हेतवः विद्याभेदाः प्रतायन्ते। कस्य प्रतायन्ते इत्युक्ते विस्तीर्यन्ते। तो विस्तीर्यन्ते अर्थात विस्तारं कुर्वन्ति, विस्तृताः भवन्ति। विस्तृताः प्रतायन्ते इत्युक्ते विस्तृताः भवन्ति, नैकरूपत्वं प्राप्नुवन्ति। तदा अत्र कथयति एतत्तु उत्तरार्धस्य वर्तते। ततः पूर्वं वर्तते लोकानां विधातुः। तस्य लोकानां विधातुः, लोकानां विधातुः तस्य अंगोपांग निबंधनाः ज्ञान संस्कार हेतवः विद्याभेदाः प्रतायन्ते। अयं कश्चन विशिष्टः अन्वयक्रमः वर्तते। पूर्वं लोकानां विधातुः, अयं यः लोकः वर्तते, इदं यज्जगत् वर्तते, तस्य लोकानां अर्थात घटपटादि युक्तानां लोकानां विधातुः, लोकानां विधातुः। विधातुः इत्युक्ते उपदेशकर्तृत्वेन, उपदेशकर्तृत्वेन यः किं वर्तते, उपदेशकर्तृत्वेन यः तस्य पोषकः अथवा उपदेशकर्तृत्वेन तस्य बोधकः यः वर्तते, प्रकाशकः यः वर्तते। यतो हि तत्र आगच्छति अयम् इदमन्धतमः कृष्णम्
जायेत भुवनत्रयम् यदि शब्दाः वयं ज्योतिः आसंसारं न दीप्यते। तो तत्र कथयति इदम् अंधतमः कृत्स्नं जायेत भुवनत्रयम् भुवनत्रयम् अंधतमः कृत्स्नं भुवनत्रयम् अंधतमः जायेत यदि शब्द रूपात्मिका ज्योति न स्यात्। जायेत भुवनत्रयम् यदि शब्दा वयं ज्योति न भवेत् आसंसारं न दीप्यते। संपूर्णस्य संसारस्य बोधकः कः वर्तते? तो विद्या कः वर्तते? प्रणवरूपः यः तत्र प्रणवरूपा या विद्या वर्तते सा एव विद्या बोधिका वर्तते। प्रणवरूपं यत् तत्त्वं वर्तते तदेव तत्त्वं बोधकं वर्तते। त अतएव कथयति लोकानां घटपटात्मकं घटपटात्मकः यः लोकः वर्तते घटपटात्मकं यज्जगत् वर्तते तस्य जगतः विधातुः तत्र उपदेशकर्तृत्वेन तत्र यः विधान तत्र विधान कर्तुः विधातुः उपदेशकर्तृत्वेन विधान कर्तुः अर्थात उपदेशं करोति संपूर्णं जगत् प्रकाशयति तेन प्रकाशेन एतत् संपूर्णोऽपि व्यवहारः उपपद्यते। संपूर्णोऽपि व्यवहारः उत्पद्यते तस्य प्रमाणभूतम् इदं पद्यं वर्तते यत् इदमन्धतमः कृत्स्नं जायेत भुवनत्रयम् यदि शब्दा वयं ज्योतिः आसंसारं न दीप्यते। अतएव अत्र किं वर्तते? तत्र विधातुः अर्थात विधानकर्तृत्वम् अत्र वर्तते। उपदेशकर्तृत्वेन अत्र विधानकर्तृत्वं वर्तते अर्थात संपूर्णं जगत् प्रकाशयति प्रकाशात्मकं विधानं करोति। तो एतद् वर्तते प्रकाशात्मकं विधानं करो लोकानां विधातुः तस्य प्रणवस्य। पुनः अंगोपांग निबंधनाः अंगानि अंगानि च उपांगानि च अंगानि च और उपांगानि च निबंधनम मूलम येषां ते अंगोपांग निबंधनाः। अर्थात मूलम किं वर्तते? अत्र मूलत्वम् अस्य ओंकारस्य अस्य प्रणवस्य अंगत्वेन उपांगत्वेन मूलता वर्तते। यतो हि साक्षात् प्रणवस्य ज्ञानं कदाचित् कर्तुं न वयं शक्नुमः अतएव तस्य विस्तारः वर्तते तस्य प्रणवस्य विस्तारः वर्तते। तो तदेव कथयति अत्र किं वर्तते? तस्य प्रणवस्य अंगानि वर्तन्ते। त अंगानि षडंगानि जानन्ति एव यत् षडंगानि तत् छन्दः पादौ तु वेदस्य हस्तौ कल्पोऽथ पठ्यते ज्योतिषाम् अयनं चक्षुः निरुक्तं श्रोत्रमुच्यते शिक्षाघ्राणं तु वेदस्य मुखं व्याकरणं स्मृतम्। अनेन प्रकारेण तत्र षडंगानि वर्तन्ते। तो अंगानि उपांगानि तथैव धर्मशास्त्रादीनि यानि वर्तन्ते तानि उपांगानि वर्तन्ते। यथा षड्दर्शनादिकं यत्किमपि वर्तते तत्सर्वम् उपांगत्वेन समायाति। तो प्रणवस्य तस्य प्रणवस्य अंगानि षड्विध अंगानि वर्तन्ते उपांगानि अपि वर्तन्ते। तो उपांगानि अंगानि एतत् सर्वं मूलत्वेन वर्तते। अंगानि उपांगानि मूलं येषां ते अंगोपांग निबंधनाः। तो
तो एतद् वर्तते अर्थात अंगत्वेन तत्र ज्ञातुं शक्नुमः। ए अंगानां ज्ञानानन्तरं तत्र प्रणवस्य ज्ञानं भविष्यति, एतत् मूलं वर्तते। उपांगानां यद् ज्ञानं वर्तते तस्य ज्ञानानन्तरं तस्य प्रणवस्य ज्ञानं भवितुम् अर्हति। तो एतत् अंगोपांग निबन्धनाः विद्याभेदाः। एतदेव भेदः, एतत् सर्वं गृहीत्वैव भेदाः वर्तन्ते, भेदाः प्रतायन्ते। पुनः कथयति किम् अत्र कावश्यकता वर्तते भेदस्य, यतोहि यदि प्रयोजनं नास्ति तदा भेदस्य कावश्यकता वर्तते। तदा कथयति नहीं, अत्र प्रयोजनं वर्तते ज्ञान संस्कार हेतवः। ज्ञानम एव ज्ञानस्य संस्कारः, ज्ञान संस्कारः एव हेतुः यत्र सः ज्ञान संस्कार हेतुः ते ज्ञान संस्कार हेतवः उपांगानि अंगानि विद्याभेदाः वर्तन्ते। अर्थात यदि उपांगानां अंगानां ज्ञानं भेदात्मकं यत् अंगानाम् उपांगानां ज्ञानं भवति तस्यैव प्रणवस्य यत् मूलरूपं वर्तते तेन ज्ञान संस्कारः भवति, तेन ज्ञान संस्काराः जायन्ते, ज्ञानस्य संस्कारः भवति। अनेन प्रकारेण अत्र तात्पर्येण तत्र संपूर्णं गृहीत्वा तात्पर्येण यदि पश्यामः, तात्पर्यं पश्यामः चेत् आचार्याणां भर्तृहरीणाम् इदं तात्पर्यं वर्तते यत् तस्यैव प्रणवरूपस्य उपांगानि अंगानि च वर्तन्ते। एतत् अंगानि उपांगानि ज्ञानस्य संस्कार कारणानि वर्तन्ते। अतएव अत्र विद्यायाः भेदाः वर्तन्ते, विद्याभेदाः विस्तृताः भवन्ति इति। एक बार अगर हिंदी में चर्चा करें तो तात्पर्य आचार्य का ये है कि अभी पूर्व श्लोक में आचार्य ने कहा कि जो प्रणव है वही प्रणव एक ऐसा है जो विशुद्ध है, सत्य है और जिसमें किसी भी वाद का विरोध नहीं है। तो यह इन्होंने स्पष्ट किया कि किसी भी वाद का विरोध नहीं है उस प्रणव विद्या में, वह विद्या विशुद्ध है। ये सारी व्याख्याओं को उन्होंने पूर्व श्लोक में कहा। प्रश्न ये आया कि यदि एक ही वो है, एक ही विद्या है, एक ही प्रणव रूप में प्रणव रूप से युक्त वो विद्या है, वही विशुद्धि से युक्त है, वही सत्य है, तो फिर अनेक रूप में उसका विभाजन करने की क्या आवश्यकता। उसके उत्तर में आचार्य इस प्रकृत श्लोक को उपस्थापित कर रहे हैं कि इसलिए आवश्यक है कि यहाँ पर प्रणव रूप जो एक विद्या है उस विद्या के मूल को समझने के लिए, उस विद्या के तात्पर्य को समझने के लिए, उस विद्या के हार्द को समझने के लिए हमें अंगों की आवश्यकता होती है, उपांगों की आवश्यकता होती है। यह जो विद्या का भेद है यह अंग से अधिकृत होकर के अंग से निरूपित भेद है, उपांग से निरूपित भेद है। इसलिए उस मूल तत्व को जानने के लिए, उस प्रणव रूप मूल तत्व को जानने के लिए हमें निश्चित ही इन अंगों को और उपांगों को जानना अत्यंत आवश्यक है। और इसी उस प्रणव रूप विद्या के मूल तत्व को बताने वाले जो अंग और उपांग हैं, इन्हीं के कारण उस विद्या में भेद है। और यह अंग उपांग क्यों आवश्यक हैं, तो उसके कारण में उन्होंने बताया क्योंकि विद्या का जो संस्कार है उस संस्कार के ये हेतु हैं।
यदि व्याकरण का ज्ञान नहीं हुआ, अब आगे सद्य अग्रे व्याकरणस्य माहात्म्यं वदिष्यन्ति यत् अंगानां मध्ये यद् व्याकरण शास्त्रं वर्तते तस्य किं माहात्म्यं। तो पूर्वम अस्य तात्पर्यं तो इदमेव एतत् सर्वमेव गृहीत्वा अत्र विद्याभेदाः प्रतायन्ते, तत्र कारणं ज्ञान संस्कार हेतवः विद्याभेदाः प्रतायन्ते। ज्ञान तत्र एतत् वर्तन्ते इति अत्र पंचम श्लोकात् दशम श्लोक पर्यन्तं तस्य प्रणवरूपस्य भगवतः प्रणवरूपस्य प्रतिमायाः अथवा प्राप्ति साधनस्य व्याख्यानम् अभूत्। यतो हि प्रारम्भः कुतः आसीत् यत् वेदः एव तस्य किं वर्तते, प्रतिमा वर्तते, तस्य प्राप्तेः सात् प्राप्त्युपायोनुकारश्च तस्य वेदो महर्षिभिः इतः एव प्रारम्भः आसीत्। प्राप्त्युपायः अनुकारश्च तस्य वेदः महर्षिभिः शब्दानां यत् शक्तित्वं तस्य सा इत्यादिकं। तो तत्र इतः एव प्रारम्भः आसीत् यद् वेदः एव तस्य स्वरूपं वर्तते, तस्य प्रतिमा वर्तते। कस्य? शब्द ब्रह्मणः। तदेव वेदः एव प्राप्तेः साधनमपि वर्तते। अनेन प्रकारेण पंचम श्लोकात् एतावत् पर्यन्तं ब्रह्मणः प्राप्तेः उपायः साधनम् अथ च प्रतिमा निरूपिता। अग्रे आशंका जायते यदि प्रणव रूप विद्या वेद विद्या वर्तते तस्य शब्द ब्रह्मणः स्वरूपं प्रतिमा प्राप्तेः साधनं यदि वेद एव वर्तते चेत् वेदस्यैव अध्ययनं कर्तव्यं, वेदाध्ययनेनैव मोक्षप्राप्तिः कर्तुं शक्नुमः। तदर्थं व्याकरणस्य अध्ययनं किमर्थं? किं प्रयोजनं वर्तते व्याकरणाध्ययनस्य? इदानीं व्याकरणाध्ययनस्य प्रयोजनं प्रतिपादयन्तः आचार्याः भर्तृहरयः वेदाध्ययनस्य प्रतिपादनं कृतवन्तः। अत्र मुख्यं लक्ष्यम् आसीत् यत् सर्वैः व्याकरणम् अध्येतव्यम् इति प्रयोजनम् आसीत्। परन्तु आचार्यैः भर्तृहरिभिः किं प्रतिपादितं यत् वेदाध्ययनम् अवश्यं कर्तव्यं, तदेव प्राप्तेः तस्य ब्रह्मणः प्राप्तेः शब्द ब्रह्मणः प्राप्तेः साधनं वर्तते, अथ च प्रतिमा अनुकारः प्रतिमा वर्तते। तो इदानीं सर्वे वेदाध्ययने प्रवृत्ताः भविष्यन्ति, कश्चनपि व्याकरणाध्ययने प्रवृत्तो न भविष्यति। तत्र एतादृशीं विचिकित्सां शंकां मनसि निधाय अग्रे व्याकरणाध्ययनस्य प्रयोजनं वदति। 11 श्लोकात् 22 श्लोकपर्यन्तं व्याकरणाध्ययनस्य प्रयोजनं वर्तते। यद्यपि वेदराशिः तस्य प्रणवस्य वेदराशिः तस्य शब्द ब्रह्मणः अनुकारः वर्तते, प्राप्तेः साधनं वर्तते, तथापि व्याकरणाध्ययनमन्तरेण तस्य शब्द ब्रह्मणः ज्ञानं कर्तुं नैव पारयामः। व्याकरणाध्ययनानन्तरमेव तस्य शब्द ब्रह्मणः ज्ञानं कर्तुं पारयामः। यतो हि अंगेन उपांगेन सन्नद्धा या विद्या वर्तते, प्रणव रूप विद्या वर्तते, सा विद्या मोक्षकारिणी भवति। तत्र अंगस्य अंगानां ज्ञानं यावत् न भविष्यति, उपांगानां ज्ञानं यावत् न भविष्यति, अथवा तेषु
अंगेषु उपांगेषु यत् मुख्यं वर्तते तस्य ज्ञानं यावन्न भविष्यति तावत् तस्याः प्रणव रूप विद्यायाः ज्ञानं भवितुं नार्हति। अतएव कथयति यत् इदानीं वेदाध्ययनस्य प्रयोजनं नास्ति अपितु व्याकरणाध्ययनस्य प्रयोजनं वर्तते। व्याकरणम् अन्तरेण वेदस्य ज्ञानं नैव कर्तुं शक्नुमः, वेदस्य ज्ञानं नैव कर्तुं, यतोहि तत्र कथयति नै केवलं शब्द, तत्र शब्दस्य बारंबारम् उच्चारणेन यत् कंठस्थीकरणं शब्दानां भवति तदेव मोक्ष साधकं न भवति। तत्र कथयति आचार्याः पतञ्जलयः यत् पश्यन् अपि न पश्यति, तत्र शृण्वन् अपि न शृणोति। तो तत्र अपश्यन् न ददर्शवाच्यम् अशृण्वन् न शृणोत्येनां तत्र उतो तस्मै तन्मं विसस्रे जायेव पत्य उसति सुवासा। तो तत्र कथयति कि तत्र एकः कश्चन वर्तते यः पश्यन्नपि न पश्यति तत् शृण्वन्नपि न शृणोति। उतत्वः पश्यन् न ददर्शवाच्यम् उतत्वः शृण्वन् न शृणोत्येनाम् उतो तस्मै तन्मं विसस्रे जायेव पत्य उसति सुवासा। अस्तु, अग्रे व्याकरणाध्ययनस्य यत् प्रयोजनं वर्तते तत्र प्रवेशामः। तो इस तरह से व्याकरणाध्ययन के प्रयोजन को अब बताने की आरंभता करते हैं। व्याकरणाध्ययन का प्रयोजन क्या है इसको अब बता रहे हैं। प्रथमः श्लोकः तत्र आगच्छति आसन्नं ब्रह्मणस्तस्य तपसाम् उत्तमं तपः प्रथमं छन्दसाम् अंगम प्राहुः व्याकरणं बुधाः। पश्यन्तु, आसन्नम अत्यंत समीपम, आसन्नम अत्यंत समीपम, कस्य आसन्नता सामीप्यम, तो सामीप्यम केन सह वर्तते तस्यां जिज्ञासायां कथयति ब्रह्मणः तस्य शब्द ब्रह्मणः तस्य ब्रह्मणः आसन्नम अतीव सामीप्यम धारयति, अतीव समीपे वर्तते। कः वर्तते इति अग्रे कथयन्ति। परन्तु प्रथमम् आचार्येण उक्तं यत् तस्य शब्द ब्रह्मणः अतीव सामीप्यं धारयति, आसन्नं वर्तते। किं वर्तते तदा अपरमपि किं कथयति तपसाम् उत्तमं तपः, नैकविध तत्र तपांसि वर्तन्ते, नैकविध तपांसि वर्तन्ते। तत्र किं कथयति उत्तमं तपः, उत्तमं तपः अर्थात तत् यदि किं वर्तते निष्काम वर्तते सकाम कर्म वा वर्तते, निष्काम तपः वर्तते सकाम वा तपः वर्तते, समेषां तपसाम् उत्तमं तपः एतत् वर्तते। पुनः जिज्ञासा भवति किं तत्र एतादृशं किं वर्तते यत् उत्तमः तपः वर्तते। ब्रह्मणः तस्य ब्रह्मणः आसन्नं वर्तते तपसां नैकविध कर्मणाम् उत्तमं तपः वर्तते, उत्तमं कर्म वर्तते इति किं वर्तते तदा कथयति अपरमपि कथयति प्रथमम् एव छन्दसां प्रथमम् अंगम, यत् वेदस्य अंगानि वर्तन्ते तेषु अंगेषु
प्रथमम अंगम वर्तते, तेषु अंगेषु प्रथमम अंगम वर्तते। तो प्रथमम छंदसाम प्रथमम अंगम वर्तते। तदनंतरम कथयति किम एतद् वर्तते, एतद् गुण विशिष्टम किम वर्तते, तदा कथयति व्याकरणम। व्याकरणम एव एतद् गुण विशिष्टम वर्तते। कैरुक्तम, यदि कश्चन वैयाकरणः एतादृशं कथयति यत् व्याकरणम् एव मोक्षं प्रददाति, अन्यानि शास्त्राणि मोक्षं न दातुं शक्नुवन्ति चेत् वैयाकरणः स्वार्थवशात् वक्तुं शक्नोति। यत् सर्वे बालकाः व्याकरणं पठन्तु इति स्वार्थवशात् सः वक्तुं शक्नोति यत् व्याकरणाध्ययनेनैव मोक्षप्राप्तिः भवति। अतएव अत्र कथयति वैयाकरणाः एतादृशं न वदन्ति। कश्चन वैयाकरणः एतादृशः शाब्दिकः एतादृशः नास्ति यः कथयति यद् व्याकरणाध्ययनेनैव मोक्षप्राप्तिः भवति, अपितु बुधाः ये विद्वांसः वर्तन्ते, यस्य कस्यचित् विषयस्य ये विद्वांसः वर्तन्ते, ते विद्वांसः प्राहुः, ते बुधाः प्राहुः, न तु वैयाकरणाः। वैयाकरणाः केवलं न वदन्ति यत् व्याकरणाध्ययनेन तत्र मोक्षप्राप्तिः भवति, अपितु बुधाः ये विद्वांसः तत्तच्छास्त्रेषु कृतभूरिपरिश्रमाः ये निरक्षीरविवेकिनः विद्वांसः बुधाः वर्तन्ते, ते व्याकरणं प्राहुः। कीदृशं व्याकरणं, तदा सम्पूर्णं तस्य व्याकरणस्य सम्पूर्णं स्वरूपकथनं, सम्पूर्णं वैशिष्ट्यं वदति। प्रथमं वैशिष्ट्यं व्याकरणस्य वर्तते तस्य ब्रह्मणः आसन्नं वर्तते, अतीव समीपे वर्तते। तस्य शब्द ब्रह्मणः अतीव समीपे वर्तते। व्याकरण माध्यमेनैव तत्र नः तत्र कथयति, व्याकरणेनैव तत्र तस्य प्राप्तिः कर्तुं शक्नुमः, तस्य प्राप्तिः कर्तुं शक्नुमः केन, व्याकरणेनैव। तो प्रथमं तत्र वैशिष्ट्यं वर्तते, तस्य ब्रह्मणः आसन्नम् इदं शास्त्रं व्याकरण शास्त्रं वर्तते, व्याकरणं वर्तते। तो आसन्नं तस्य ब्रह्मणः। अपरम् उत्तमं तपः वर्तते, तपसां कर्मणां नैकविध कर्मणां निष्काम सकाम कर्मणां तत्र उत्तमं तपः, उत्तमं कर्म, उत्तमं व्याकरणाध्ययनं। तपः इत्युक्ते अध्ययनं, तो ते तत्र तपसाम् अर्थात् नैकविध अध्ययनानां मध्ये उत्तमम् अध्ययनं वर्तते। तत्र सर्वविध उपकारित्वेन अध्ययनं वर्तते व्याकरणाध्ययनं। तो तपसाम् उत्तमं तपः, उत्तमम् अध्ययनं वर्तते। अपरं छन्दसां प्रथमम् अंगम अर्थात प्रथम इत्युक्ते प्रमुख अंगम वर्तते, मुखम वर्तते। तो एतादृशं व्याकरणं वर्तते। कैरुक्तं, तो एतादृशं व्याकरणं वर्तते। अस्य एतादृशं व्याकरणं वर्तते इति कः कथयति, तदा कथयति बुधाः विद्वांसः व्याकरणम् एतादृशं वर्तते इति कथयन्ति। तात्पर्य हिंदी में एक बार हम समझ लें कि अब यहाँ से व्याकरणाध्ययन के प्रयोजन को प्रज्ञापित करते हुए आचार्य कहते हैं कि यह व्याकरणाध्ययन जो है, यह व्याकरण जो है, ये एतद गुण विशिष्ट है। पहले इस व्याकरण के गुण को समझ लीजिए, इसके वैशिष्ट्य को समझ लीजिए, तब आप इसका अध्ययन करिएगा। तो क्या वैशिष्ट्य है? तो इन्होंने कहा कि शब्द ब्रह्म प्राप्ति में सबसे अधिक उपकारी आसन्न है। अगर आपने व्याकरणाध्ययन किया तो निश्चित ही शब्दात्मक जो ब्रह्म है, उस शब्दात्मक ब्रह्म की प्राप्ति अवश्यम भावी है।
तो इसलिए उस ब्रह्म की प्राप्ति में सर्वाधिक उपकारी व्याकरण है। यही आसन्नम का तात्पर्य है। तो आसन्नम, आसन्न माने सामीप्य हमने बताया ही। तो सामीप्य किसका? तो उस ब्रह्म का सामीप्य हो जाता है व्याकरणाध्ययन से। तो आसन्नम ब्रह्म, तस्य ब्रह्मण आसन्नम। और क्या है? तो कहा उत्तम तप है। अध्ययन, जितने अध्ययन हैं, अध्ययन रूप जितने तप हैं, चाहे वो वेद का वेदाध्ययन हो, तत्र दर्शनाध्ययन हो, धर्मशास्त्राध्ययन हो, इन सारे अध्ययनों में सर्वोत्तम अध्ययन, सर्वोत्तम तप व्याकरण, व्याकरणाध्ययन रूप तप है। तो उत्तमम तपः। और क्या है कि जितने अंग हैं, वेद के जितने अंग हैं, उन सारे वेद के अंगों में यह अंग जो है, व्याकरण रूप जो अंग है, यह अंग प्रमुख अंग है, प्रथम अंग है। तो ये प्रथम अंग हुआ। प्रथम इत्युक्ते मुख्यम, तो मुख्य अंग है। तो छंद के, छंदसाम अर्थात वेदानाम प्रथमम अंगम माने मुख्यम अंगम। एतस्य व्याकरण शास्त्र से ज्ञानानंतरम समेषाम ज्ञाना, समेषाम तत्र अंगानाम ज्ञानम सुतराम सिद्ध्यति। सभी अंगों का ज्ञान स्वतः हो जाता है, इसलिए ये प्रमुख है। जैसे मुख, मुख में खाने से सभी अंगों को उसका रस प्राप्त हो जाता है, सभी अंगों को उसका जो बल है वह प्राप्त हो जाता है। केवल मुख से भोजन करने पर केवल उस मुख से किया गया भोजन और उसके द्वारा जो प्राप्त बल वो केवल मुख को प्राप्त नहीं होता है, अपितु सारे अंगों को प्राप्त होता है। उसी तरह से व्याकरणाध्ययन से केवल व्याकरण का ही ज्ञान नहीं होता है, अपितु संपूर्ण विद्या का ज्ञान और उसके साथ ही प्रणव रूप जो मोक्ष प्रदायिनी विद्या है, प्रणव युक्ता जो मोक्ष प्रदायिनी विद्या है, उस विद्या का भी ज्ञान हो जाता है। तो इसलिए प्रथमम छंदसाम, छंदसाम प्रथमम अंगम कहा। इसको कौन कहा? यदि वैयाकरण कहता है कि व्याकरणाध्ययन से ही मोक्ष होता है, तो वह विश्वस्त नहीं है, क्योंकि अपने विषय की व्याख्या, अपने विषय का विस्तार, अपने विषय का अध्ययन कराने के लिए सब प्रवृत्त होते हैं। तो वैयाकरण भी कहेगा कि भाई व्याकरण ही पढ़िए। तो कहा वैयाकरण नहीं कहते हैं, ऐसा कौन कहता है? बुधाहा। तो बुधाहा इत्युक्ते तत्तच्छास्त्र निष्णाताः विद्वांसः, जो प्रविष्ट विद्वान हैं अपने अपने शास्त्रों में, ऐसे प्रविष्ट विद्वान जो हैं, वो प्रविष्ट विद्वान कहते हैं कि व्याकरणाध्ययन से ही मोक्ष प्राप्ति संभव है। तो इस तरह से प्रथमम छंदसाम अंगम प्राहु व्याकरण बुधा, यह प्रथम श्लोक इन्होंने व्याकरणाध्ययन के प्रयोजन में कहा। ऐसे ही अन्य श्लोकों के द्वारा, अर्थात 11 श्लोकात् आरभ्य 22 श्लोक पर्यंतम व्याकरणाध्ययन से प्रयोजनम वर्तते। वस्तुतः विषयस्य अर्थात ब्रह्मकांडस्य विषयस्य आरंभता बहु अग्रे 24 यह श्लोकः वर्तते। द्वा उपादान शब्देषु शब्दौ शब्दविदो विदुः एको निमित्तं शब्दानाम् अपरोर्थे प्रयुज्यते इत्यतः एव प्रकरणस्य वस्तुतः आरंभता वर्तते। ततः पूर्वं तु तत्र अध्ययनस्य प्रयोजनं, तस्य ब्रह्मणः स्वरूपकथनम् इत्यादिकं सर्वं वर्तते। अनेन प्रकारेण अत्र कालस्य अत्रैव समापनं भवति। तो काल दृष्ट्या वयम् अत्रैव विरमामः। यतो हि कालमर्यादया कालशक्तिमुपाश्रिताः वैयाकरणाः अपि कालशक्त्या एव सर्वं कुर्वन्तः भवन्ति। अत एव कालशक्तिः कथयति इदानीम् अस्माकं कालः समापने वर्तते। अतएव अत्रैव एतदेव उक्त्वा
तत्र भवतः सर्वान् हृदयेन तत्र हृदयेन प्रणम्य अभिवन्द्य अत्रैव विरमामि अथ च निवेदयामि यत् अग्रे भवन्तः सर्वे सन्नद्धाः भवन्तु, अत्र उपस्थिताः भवन्तु, येन सोत्साहं वयं चर्चयामः, वयं चर्चयिष्यामः, तत्र शास्त्राध्ययनं कुर्मः। अस्तु, एतदुक्त्वा विरमामि, सर्वान् नमामि च।